श्री गुरुभ्यो नमः हरिः ओम। गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्रृण्वन्नोतिभिस्सेदसादनम् महागणपतये नमः। ॐ हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। ॐ शांति शांति शांति। ॐ नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये अम्बिकापदय उमापदये पशुपतये नमो नमः। ऋतगं सत्यं परं ब्रह्मपुरुषं कृष्णपिंगलं ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदाशिवोम्। ॐ भूर्भुवः सुवः ॐ नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्वमाम् भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमःश्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्य सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य। त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। ये ते सहस्रमयुतं पाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे। मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्।
ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ शांति शांति शांति। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ॐ शांति शांति शांति। हरिः ॐ। सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शांति शांति शांति। ॐ शन्नो मित्र शं वरुण शन्नो भवत्वर्यमा शन्न इंद्रो बृहस्पति शन्नो विष्णुरुक्रम नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शांति शांति शांति। ॐ भद्रं कर्णे भिश्रिनुयाम देवा भद्रं पश्ये माक्षभिर्यजत्रा स्थिरैरङ्गैस्तुष्टुवागुंसस्तनुभिः व्यशेमदेवहितैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शांति शांति शांति। ॐ भद्रं कर्णे भिश्रिनुयाम देवा भद्रं पश्ये माक्षभिर्यजत्रा स्थिरैरङ्गैस्तुष्टुवागुंसस्तनुभिः व्यशेमदेवहितैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शांति शांति शांति। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमः ओषधीभ्यः
नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ओम शांति शांति शांति। ओम यश्चंदसाम ऋषभो विश्वरूप छंदोभ्योध्यमृतात् संभवूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जोभा मे मधुमत्तमाम् कर्णाभ्यां भूर्विश्रुवम् ब्रह्मणकोशोऽसि मेधयापीतम् श्रुतं मे गोपाय। ॐ शांति शांति शांति। ॐ तच्छंयोरावृणीमहे गात्वै यज्ञाय गात्वै यज्ञपदये दैवी स्वस्तिरस्तु न स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे। ॐ शांति शांति शांति। ॐ मधुवातार्तायते मधुक्षरन्ति सिन्धव माध्वीर्न संतोषधी मधुनक्त मुतोषसि मधुमत्पार्थिवगुं रज मधुद्यौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमागुम् अस्तु सूर्य माध्वीर्गावो भवन्तु न। ॐ मधु ॐ मधु ॐ मधु। ॐ वाङ् मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविर्म एधि वेदस्य माणीस्थ श्रुतं मे मा प्रहासि अनेनाधीतेनाहोरात्रान् सन्दधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु मामवतु वक्तारमवतु वक्तारम्। ॐ शांति शांति शांति। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शांति शांति शांति। हरिः ॐ ईशावास्यमिदघ्नं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथामागृधः कस्य स्विद्धनम्।
कुर्वन्नेवेह कर्माणि जिजीविषेच्छतघ्नं समाम् एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे असूर्यानामते लोका अंधेन तमसावृता तागस्ते प्रेत्याभिगच्छन्ति ये केच आत्महनो जना अनेजदेकं मनसो जवीयो नैन देवा आप्नुवन् पूर्वमर्षत् तद्धावतो ज्ञानत्येति तिष्ठत्तस्मिन्नपो मातरश्वा दधाति तदेजति तन्नैजति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानन्ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानत तत्र को मोहः कः शोक एकत्वमनुपश्यत सपर्यगाच्छुक्रमकायमभ्रणमस्नाविरगं शुद्धमपापविद्धम् कविर्मनीषी परिभुः स्वयं भूर्याथा तथ्यतोऽर्थान् व्यदधाच्छाश्वतेभ्यः समाभ्यः अन्धन्तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमोय उविद्यायागुं रता अन्यदेवाहुर्विद्ययान्यदाहुरविद्यया इति शुश्रुमधीराणायेन्नस्तद्विचचक्षिरे विद्याञ्चाविद्याञ्च यस्तद्वेदोभयज्ञः सह अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमोय उसम्भूत्यागं रताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीरानायेन्नस्तद्विचचक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदोभयज्ञः स विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापेतं मुखम् तत्त्वं पूषन्नपावृणु सत्यधर्माय दृष्टये पूषन्नेकर्षे यमसूर्यप्राजापत्यव्यूहरश्मिन् समूहते जो यत्ते रूपं कल्याणकमन्तत्ये पश्यामि
योऽसावसौ पुरुषः सोऽहमस्मि वायुरनिलममृतमथेदं भस्मान्तगशरीरम् ॐ क्रतोस्मर कृतज्ञस्मर क्रतोस्मर कृतज्ञस्मर अग्ने नय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 हरिः ॐ ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति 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 हरिः ॐ अथ पुरुषोह वै नारायणो कामयत प्रजास्रिजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणाद् ब्रह्मा जायते नारायणाद् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणाद् द्वादशादित्या रुद्रावसवः सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यद्भूतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित्
य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रवः सर्वमायुरेति विन्दते प्राजापत्यगं रायस्पोषङ्गौ पत्यम् ततो मृतत्वमश्नुते ततो मृतत्वमश्नुत इति य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकधा समभरत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्म संसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यते तदिदं परं पुण्डरीकं विज्ञानधनम् तस्मात्तदिदावन्मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकन्नारायणम् कारणरूपमकारपरब्रह्मोम् एतदथर्वशिरो योधीते प्रातरधियानो रात्रकृतं पापन्नाशयति सायमधियानो दिवसकृतं पापन्नाशयति माध्यन्दिनमादित्याभिमुखोधियानः पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायणपुण्यं लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति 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 हरिः ॐ हरिः ॐ इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्था मदानिषगं सिषद्विश्वे
देवासूक्तवाच पृथिवीमा धर्मा हिगुंसिर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नु मदन्तु ॐ शान्ति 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदम् माहं ब्रह्म निराकुर्याम् मामा ब्रह्म निराकरोद् अनिराकरणमस्त्वनिराकरणं मेस्तु तदात्मनि निरधेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ॐ शान्ति शान्ति शान्तिः हरिः ॐ सङ्गच्छध्वं संवदध्वं संवो मनांसि जानदाम् देवाभागै यथा पूर्वे सञ्जानान उपासते समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषाम् समानं मन्त्रमभिमन्त्रयेव समानेन वो हविषा जुहोमि समानीव आकूतिः समाना हृदयानिव समानमस्तु वो मनो यथा वस्सु सहासति ॐ शान्ति शान्ति शान्तिः हरिः ॐ अथ पुरुष सूक्तम् ॐ तच्छञ्योरावृणीमहे गात्वै यज्ञपतये दैवी स्वस्तिरस्तु न स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्त्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोज्यायाग्निश्च पुरुषः
पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदैत्पुरुषः पादस्येह भवात् पुनः ततो विश्वं व्यक्रामत् साशनानशने अभि तस्माद् विराड जायत विराजो अधिपुरुषं सजातो अत्यरिच्यतं पश्चाद् भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतं वसन्तो अस्यासीदाज्यम् ग्रीष्म इध्म शरद्धवे सप्तास्यासन् परिधयः त्रिसप्तसमिधकृता देवायद्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुम् तै यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद् यज्ञात् सर्वहुतः संभृतं पृषदाज्यं पशुग्नस्ताग्नश्चक्रेवायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद् यज्ञात् सर्वहुतः ऋचस्सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयानतः गावोह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधु गतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु का वूरुपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः पदभ्यागुं शूद्रो अजायत चंद्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पदभ्यां भूमिर्दिश श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम्
आदित्यवर्णन्तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्र तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् तेहनां महिमानः सचन्ते यत्र पूर्वे सन्ति अद्भिसंभूत पृथिवीसाम विश्वकर्मण समर्थताधी सत्वष्टा विद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्तं सप्तस्तात् तमेवं विद्वानमृत इह भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीणां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहित पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मन् जनयन्त देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छञ्योरावृणीमहे गात्वे यज्ञाय गात्वे यज्ञपतये दैवी स्वस्तिरस्तु न स्वस्तिर्मानुषेभ्य मानुषेभ्य ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति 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 हरिः ॐ अथ नारायण सूक्तम् ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै
तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति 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 हरिः। ओम सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुवं विश्वनारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिं। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परम् नारायणपरं ब्रह्म तत्त्वं नारायणः परम् नारायणपरो ध्याता ध्यानं नारायणः परम्। यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितम् अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधोनिष्ठ्यावितस्त्यान्ते नाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं वत्या कोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुख सोग्रभुग् विभजन् तिष्ठन्नाहारमजरकवि तिर्यगोर्ध्वमधशायीरश्मयस्तस्य सन्तता सन्तापयति स्मं देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थाद् विद्युल्लेखेव भास्वराम् नेवारशोकवत्तन्वी पीताभास्वत्यणुपमाम् तस्याशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट् ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। सहनावतु सहनौ भुनक्तु सहवीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः हरिः। ॐ
अम्भस्य पारे भुवनस्य मध्ये नाकस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुंषि समनुप्रविष्टः प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदगुं सञ्च विचैति सर्वं यस्मिन् देवा अधिविश्वे निषेदु तदेव भूतं तदुभव्यमा इदं तदक्षरे परमे व्योमन् येनावृतं खञ्च दिवं महींच येनादित्यस्तपति तेजसा भ्राजसा च यमन्तः समुद्रे कवयो वयन्ति यदक्षरे परमे प्रजाः यतः प्रसूता जगतः प्रसूतीतो येन जीवान् व्यचसर्ज भूम्याम् यदोषधीभिः पुरुषान् पशुगश्च विवेश भूतानि चराचराणि अतः परन्नान्यदणीयसगुं हि परात्परं यन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुरानन्तमसः परस्तात् तदेव वर्तं तदु सत्यमाहुस्तदेव ब्रह्म परमं कवीनाम् इष्टापूर्तं बहुधा जातं जायमानं विश्वं बिभर्ति भुवनस्य नाभिः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमाः तदेव शुक्रममृतं तद्ब्रह्म तदापः स प्रजापते सर्वे निमेषा जज्ञिरे विद्युतः पुरुषादधि कलामुहूर्ता काष्ठाश्चाहोरात्राश्च सर्वशः अर्धमासा मासा ऋतवः संवत्सरश्च कल्पन्ताम् स आपः प्रदुगे उभे इमे अन्तरिक्षमथो सुवः नैनमूर्ध्वन्न तिर्यञ्च न मध्ये परिजग्रभत् न तस्येषे कश्चन तस्य नाम महदियशः न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम् हृदा मनीषा मनसाभिकृप्तो य एनं विदुरमृतास्ते भवन्ति अद्भ्यः सम्भूतो हिरण्यगर्भ इत्यष्टौ एष हि देवः प्रदिशो नु सर्वा पूर्वो हि जातः स उगर्भे अन्तः स विजायमानः स जनिष्यमाणः प्रत्यङ्मुखास्तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्मात् सम्बाहुभ्यान्नमति सम्पतत्रैर्ध्या वा पृथिवी जनयन् देव एकः वेनस्तत्पश्यन् विश्वा भुवनानि विद्वान् यत्र विश्वं भवत्येकनीळम् यस्मिन्निदगं सञ्च विजैकगं स ओतः प्रोतश्च बिभुः प्रजासु प्रतद्वोचे अमृतं नु विद्वान् गन्धर्वो नाम निहितं गुहासु
सूत्रेण पदानि हिता गुहासु यस्तद् वेद सवितुः पिता सत् स नो बन्धुर्जनिता स विधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशानास्तृतीये धामान्यभ्यैरयन्त परिद्या वा पृथिवी यन्ति सद्यः परिलोकान् परिदिशः परिसुवः ऋतस्य तन्तुं विततं विचृत्य तदपश्यत्तदभवत् प्रजासु परीत्य लोकान् परीत्य भूतानि परीत्य सर्वा प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिस्सम्बभूव सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिं मेधामयाशिषम् उद्दीप्य स्वजातवेदोपघ्नन्निर्वृतिं मम पशुगश्च मह्यमावह जीवनं च दिशो दिश मानो हि गुंसि जातवेदो गामश्वं पुरुषं जगत् अबिभ्रदग्न आगहि श्रिया मा परिपातय पुरुषस्य विद्म सहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदगुंष्ट्राय धीमहि तन्नो नारसगुंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ।